Jai Shri Krishna. In our Essence of Bhakti series, on the day of Chaitra Purnima, we are delighted to present Narayaniyam, Dashakam 26, Gajendra Moksham. इन्द्रद्युम्न पाण्ड्यकण्डादिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम् कुम्भोद्भूतिः संवृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वा तैनं प्रत्यगात् सोऽपि लेभे अस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यं दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले यूतपोऽयं वशाभिः सर्वान् जन्तून्नत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्तेम्ना दिव्यदेशत्वशक्त्या सोऽयं केधा न प्रजानन् कदाचित् शैलप्रान्ते गर्मदान्तः सरस्यां यूतैः साधं त्वत्प्रणुन्नोभिरेमे सावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकानां त्वत्सेवाया वैभवाधुर्निरोधं युध्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैक्राग्यसिद्ध्यै नक्राक्रान्तं हस्तिभर्यं यदास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डो क्षिप्तैर्पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं धून्वगातीत्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाध्ये नाहमित्यप्रयाते सर्वात्मा त्वं भूरिकारुण्यवेगात् साक्ष्यारूढप्रेक्षितो भूपुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्ग्यं व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्यते दीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं दिष्ट्यं विष्णो पाहि वातालयेश नारायण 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 नारायण. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.